वेङ्कटपतेर्विष्णो परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा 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 पाहि मां पाहि अलमेल्मङ्गा। सुप्रसन्ना पाहि अलमेल्मङ्गा समुद्रतनया पाहि अलमेल्मङ्गा सुरपूजिता पाहि अलमेल्मङ्गा सरोजहस्ता देवी अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा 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 पाहि मां पाहि अलमेल्मङ्गा। जनः पवित्रेण विचर्षणिः यः पोत स पुनातु मां पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मां शुक्रेण देवदीद्यत् अग्ने कृत्वा क्रतु गुम्रणो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुणीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुणीमहे वैश्वदेवी पुनते देव्यागात् यस्यै भक्वे स्तनुवो वेदपृष्ठाः तया मदन्तः सुधमात्येषु वयज्ञस्यामपतयोरयेणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेने शिरोमयो भूः या वा पृथिवे पयसा पयोभिः ऋतावरे यज्ञये मा पुणेताम् बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि माम् येन देवा अपुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुणीमहे यः पावमानेरध्येते ऋषिभिः सम्भृतगं रसं सर्वगं सबोधमश्नाते स्वदितं मातरिश्वना पावमानेर्यो अध्येते ऋषिभिः सम्भृतगं रसं तस्मै सरस्वते दुहे क्षीरगं सर्पिर्मधुदकं पावमाने स्वस्त्ययनेः सुदुघाहि पयस्वतेः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणे स्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं
शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयं पूतं ब्रह्म पुणेमहे इन्द्रः सुनीते सह मा पुनातो सोमः स्वस्त्या वरुणः समीच्य यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ఓం నమో భగవత్యై ఇందిరాదేవ్యై నమో నమః. శుభోదయం. సుఖాన్ని కలిగించేటువంటి శ్రీ క్రోధినామ సంవత్సరం, ఉత్తరాయణం, గ్రీష్మ ఋతువు, ఆషాఢమాసం, శుక్లపక్షంతో కూడినటువంటి చక్కని పూర్ణిమాతిథిపూర్వకమైన వ్యాస పూర్ణిమ, గురు పూర్ణిమ అనేటువంటి చక్కని పూర్ణిమా దినన్నాడు అదిగో గురుమండల మధ్యస్థాయై నమో నమః అని అమ్మవారిని చక్కగా కీర్తిస్తుంది ఈ సహస్రనామం. అమ్మవారు జ్ఞానస్వరూపిణి. జ్ఞానం అనేటువంటిది గురువు గారికి చిహ్నం కాబట్టే గురుమండల రూపిణి అని అమ్మవారిని కీర్తిస్తుంది శాస్త్రము. చక్కగా అటువంటి దివ్యమైనటువంటి మూర్తి ఈ పూర్ణిమా తిథి నాడు అదిగో చక్కగా వాజస్య న ప్రాసవే మాతరం మహేమదేతిర్నామవచసాకరామహే యస్యామిదం విశ్వం భువనమావివేశ తస్యాన్నో దేవస్య పితా ధర్మసా విషక్ విశ్వే అద్య భూతే విశ్వే భవంత్వగ్నయः సమిద్ధః విశ్వే నో దేవా అవసాగమంతు విశ్వమస్తద్రవేణం పాదో అస్మే పాదో న సప్త ప్రదేశశ్చతస్రోమాపరాపతాః పాదో నో విశ్వేర్దేవేర్ధనసాదాయిరావతు వాజో నో అద్య ప్రసోవాదిదానం వాజో దేవా రతుభిః కల్పయాతే వాజో హిమా సర్వా వేదం చకార సర్వా ఆశా వాజపతిర్భవేయం వాజః పురస్తాదుతమధ్యతో నో వాజో దేవాన్ హవిషాః వర్ధయాతే వాజో హిమా సర్వా వేదం చకార విశ్వా ఆశా వాజపతిర్జయేయం सम्मासृजामि पयसा पृथिव्या सम्मासृजाम्यद्भिरोषदिभिः सोऽहं वाजग्सनेयमग्ने पयः पृथिव्यां पयवोषधिषु पयो दिव्यन्तरिक्षे पयो धाः पयस्वते प्रदिशस्वन्तु मह्यम् देवस्य द्वासविदुः प्रसावेश्विनोः बाहुभ्यां रोष्णाहस्ताभ्यां सरस्वत्यै वाचो यन्त्रेणाग्ने साम्राज्येन विषञ्चमे यथाशाल्वतधामाग्निर्गन्धर्वः तस्यौषधयोऽप्सरसो मुदो नाम सना इदं ब्रह्मक्षत्रं पादु तस्मै स्वाहा वार्ताभ्यः स्वाहा।
हिमग्नस्तनमोर्जस्वन्तं धयापां प्रपेणमग्ने शरीरस्य मध्ये उत्सञ्जुषस्व शतधारमर्वन् समुद्रियज्ञ सदा नमावेशस्वा घृतं मे मिक्ष घृतमस्य यो नर्घृत श्रुतो घृतं वस्य धामा अनश्वथमावाहमादयस्व स्वाहा घृतं वृषभवक्षे हव्यं समुद्रादो नर्मदो माम् उदारदुपाज्ञ सुनासमामृतत्तमानट घृतस्य नाम गुह्यं यदस्ते जिह्वा देवानाममृतस्य नाभे पयन्नाम प्रब्रावामा घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्माशनवच्छस्यमानञ्चतशृङ्गो वमेद्यौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वेषेर्ष सप्तहस्ताः सो अस्याम् वृथा बद्धो वृषभोरवेति महोदेवो मर्त्याम् आविवेशाम् वृथा हितं पणिभिर्गुह्यमानङ्गवे देवासो घृतमण्डविन्दन् इन्द्रयज्ञसूर्ययज्ञजानवेनादेकज्ञ स्वधया निष्ठा दक्षोः एतार्षन्ति हृद्यात्समुद्राच्छतव्रज विपुनानावचक्षे घृतस्य धारा अभिचाकशेनेरण्ययो वेतसो मध्यासाम् सम्यक् श्रावन्ते सरितो नधेना अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अर्षणवाजे काष्ठाभिन्दन्योर्मभिः पिन्वमानः अभिप्रावन्दसमाने वयोषा कल्याण्यस्मय मानसो अग्निम् घृतस्य धारा समिधो न सन्तता जोषाणो आहयति जातवेदाः अन्यायवहत मे तवा ओ अञ्जन्याना अभिचाकशे मे यत्र सोमसूयते यत्र यज्ञो घृतस्य धारा अभितत्पावन्ते अभ्यार्षतसुष्टुत्यङ्गव्यामाजिमस्मासो भद्रा द्रवेणानि धत्ता किमै यज्ञन्नायत देवता नो घृतस्य धारा मधो मत्पवन्ते धामन्ते विश्वं भुवनमधे श्रुतमन्तस्यामुद्रे हृद्यन्तरायोषे अपामने च समिधेय आभृतस्तमस्याम मधो मन्दन्तोर्म्यम् वाजश्च मे प्रसवश्च मे प्रयादिश्च मे प्रसेदिश्च मे दिदिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पादश्च मे व्यानश्च मे सोच मे चित्तञ्च महाधेदञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च आत्मा च मे तनोश्च मे शर्मा च मे वर्मा च मे अङ्गानि च मे स्थेनि च मे परोहग्नषि च मे शरीराणि च मायुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्येष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे भश्च मे हेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे मा च मे द्राघिमा च मे
वृद्धं च मे वृद्धश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे मखश्च मे संविश्च मे ज्ञात्रं च मे शेरं च मे लयश्च मे सोश्च मे पशोश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीला च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सोक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताम् चित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मरुद्धं च मरुद्भ्यश्च मे युक्तं च मे क्लुप्त्यश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् चिन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे शीलं च मे लयश्च मे शोश्च मे प्रशोश्च मे यज्ञेन कल्पन्ताम् शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवेणं च मे भद्रं च मे श्रेयश्च मे वशेयश्च मे यशश्च मे यज्ञेन कल्पन्ताम् ऊर्च मे सोमृता च मे रसश्च मे घृतं च मे मधु च मे सिद्ध्यश्च मे सपेदश्च मे विषश्च मे वृष्टश्च मे जैत्रं च महोद्भिद्यं च मे यज्ञेन कल्पन्ताम् कृतं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे दीपातुश्च मे दीर्घायुश्च मे नमित्रं च मे बाह्यं च मे सुगं च मे शयनं च मे शोषाश्च मे सुदिनं च मे यज्ञेन कल्पन्ताम् रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे प्रभु च मे प्रभु च मे पूर्णं च मे पूर्णतारं च मे क्वयावं च मे क्षेदं च मे अन्नं च मे कृश्च मे यज्ञेन कल्पन्ताम् रेहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मधुराश्च मे यज्ञेन कल्पन्ताम् अश्माः च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखादाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे त्रपो च मे श्यामं च मे लोकं च मे यज्ञेन कल्पन्ताम् अग्न्यश्च महापश्च मे विवृतश्च मवोषधयश्च मे कृष्णपत्याश्च मे कृष्णपत्याश्च मे ग्राम्याश्च मे पशवारण्याश्च मे वित्तं च मे वित्तश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसो च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे यामश्च मे इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे स्पष्टाः च मे इन्द्रश्च मे मारुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समाश्च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्नेशुश्च मे रश्मिश्च मे दाभ्यश्च मे धेपतिश्च मे वाग्नेशुश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानवश्च मे
ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वदीयाश्च मे नित्यवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्मेवतश्च मे हार्योजनश्च मे यज्ञेन कल्पन्ताम् श्रुतश्च मे समसाश्च मे वायुव्यान् च मे द्रोणकलशश्च मे ग्रावाहश्च मे दिशवाने च मे पूर्वभृश्च माधवनीयश्च मे वेदिश्च मे बर्हश्च मे स्वगाकारश्च मे वभृतश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे देदिश्च मे दिश्च मे द्योश्च मेऽङ्गुलाय शक्पारयोदिशश्च मे यज्ञेन कल्पन्ताम् व्रतञ्च मरुतवश्च मे संवत्सरश्च मे तपश्च मे अहोरात्रे ओर्वठे वे बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविज्ञासदिश्च मे त्रयोविज्ञासदिश्च मे पञ्चविज्ञासदिश्च मे सप्तविज्ञासदिश्च मे नवविज्ञासदिश्च मे एकत्रज्ञासश्च मे त्रयस्त्रज्ञासश्च मे यज्ञेन कल्पन्ताम् द्वादश च मे षोडश च मे विज्ञासदिश्च मे चतुर्विज्ञासदिश्च मे अष्टाविज्ञासदिश्च मे द्वात्रज्ञासश्च मे षट्ज्ञासश्च मे चत्वारिज्ञासश्च मे चतुश्चत्वारिज्ञासदिश्च मे अष्टाचत्वारिज्ञासदिश्च मे यज्ञेन कल्पन्ताम् त्रविश्च मे दित्यवाच्च मे दित्यौकी च मे पञ्चाविश्च मे पञ्चावे च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे यज्ञेन कल्पन्ताम् अष्टवाच्च मे पष्ठौही च मे उक्षा च मे वसा च मे वृषभश्च मे वेकश्च मे देदश्च मे यज्ञेन कल्पन्ताम् स्वाहा प्रसवाय स्वाहा पिताय स्वाहा कृतावे स्वाहा असावे स्वाहा पदाय स्वाहा मुग्धाय स्वाहा मुग्धाय वैनग्शनाय स्वाहा विनग्शनान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतय स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्तेरान्मित्राय यन्तास्यमानः ऊर्जत्वा वृष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रैः यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनो यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञेन कल्पतां ब्रह्म यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां स्वर यज्ञेन कल्पतां स्तोमश्च यजुश्च रक्तसाम च बृहच्च रथन्तरं च स्वर्देवा अगन्नामृता अभोम प्रजापत प्रजा भोम वेत् स्वाहा वाजस्य न प्रासव मातरं महेमदे दिन्नामवचसागरामः यस्यामिदं विश्वं भुवनमा विवेशतस्यान्न एव साविता धर्मा साविषक्
विश्वे अद्य मरुतो विश्व ऊते विश्वे भवन्त्वग्नयः समिद्धोः विश्वे नो देवा अवसागमन्तु विश्वमस्त्वद्रवेणं वाजो अस्मे वाजो न सप्तप्रतिशतस्रो वा परावताः वाजो नो विश्वेर्देवेर्धना साता इहावतु वाजो नो अद्य प्रसोवादिदानं वाजो देवा ऋतुभिः कल्पयते वाजो हिमा सर्वा वेरञ्चकार सर्वा आशा वाजापतिर्भवेयम् वाजः पुरस्तादुतमध्यतो नो वाजो देवान् हविषा वर्धयते वाजो हिमा सर्वा वेरञ्चकार विश्वा आशा वाजापतिर्जयेयम् सम्मासृजामि पयासा पृथिव्या सम्मासृजाम्यद्भिरोषादिभिः सोऽहं वाजज्ञसनेयमग्ने पयः पृथिव्यां पयोषधेषपयो दिव्यन्तरिक्षे पयो अध्वाः पयस्वते प्रदेशः सन्तो मह्यम् देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुभ्यां पोष्णहस्ताभ्यां सरस्वत्यै वाचो यन्त्रेणाग्ने साम्राज्येनाभिषिञ्चामि ऋतधामाग्निर्गन्धर्वः तस्यौषधयोऽप्सरसो मुदो नाम सना इदं ब्रह्मक्षत्रं पादु तस्मै स्वाहा वाक्ताभ्यः स्वाहा सज्ञाहितो विश्वसामासौर्यो गन्धर्वः तस्य मरीचयोऽप्सरसा आयुवो नाम सना इदं ब्रह्मक्षत्रं पादु तस्मै स्वाहा वाक्ताभ्यः स्वाहा सुषुम्नस्य रश्मिचन्द्रभागन्धर्वः तस्य नक्षत्राण्यप्सरसोऽभ्यकुरायो नाम सनायुधं नक्षत्रं पादु तस्मै स्वाहा स्वाहा ईशिरो विश्वव्यजावतो गन्धर्वः तस्यापो अप्सरसवोर्जो नाम सनायुधं ब्रह्मक्षत्रं पादु तस्मै स्वाहा वाक्ताभ्यः स्वाहा भुजस्व वर्णो यज्ञो गन्धर्वः तस्य दक्षिणा अप्सरसस्तावा नाम सनायुधं ब्रह्मक्षत्रं पादु तस्मै स्वाहा वाक्ताभ्यः स्वाहा प्रजापतिर्विश्वकर्मा मनो गन्धर्वः तस्य ऋक्सामान्यप्सरसयेष्टयो नाम सनायुधं ब्रह्मक्षत्रं पादु तस्मै स्वाहा वाक्ताभ्यः स्वाहा सनो भुवनस्य पदे प्रजापते यस्य उपरे गृहायस्य देहा अस्मै ब्रह्मणेऽस्मै क्षत्राय महेशर्माय च स्वाहा समुद्रोऽभिनभस्वानार्द्रदानो शम्भो मायो भोरभिमावाहि स्वाहा मारुतोऽसि मरुताङ्गणशम्भोर्मायो भोरभिमावाहि स्वाहा अवस्योरासुदुमस्वाञ्छम्भोर्मायो भोरभिमावाहि स्वाहा यास्ते अग्नेशौर्योर्चामादि तन्वन्ते रश्मिभिः ताभ्यर्नो अद्य सर्वाभिरुचे जनाय नस्कृते रुचन्नो देहि ब्राह्मणेषु रुचज्ञराजा सुनस्कृते
रुचं दिश्येषु शूद्रेषु मयेदेहि रुचारुचम् अत्वायामे ब्रह्माणावन्दमानस्तुदाशास्ते गजामानो हविर्भे एलमानो वरुणे हवोद्धुरो सज्ञा समान आयः प्रमोषि स्वर्णघर्म स्वाहा स्वर्णार्क स्वाहा स्वर्णशुक्र स्वाहा स्वर्णज्योति स्वाहा स्वर्णसूर्य स्वाहा अग्नेयो नज्मिषवासां कृतेन दिव्यज्ञसोपर्णं वयसा बृहन्तम् येन गमेमप्रध्नस्याविष्टपज्ञस्वरुहान अधिनागमुत्तमम् पक्षा अजरोपतत्र नो याभ्याभ्य रक्षाज्ञस्य बहज्ञस्यग्ने ताभ्यां पदेम सुकृतामुलोकं यत्र ऋषायो जग्मः प्राथमज पुराणाः इन्दुर्दक्षस्येन ऋता बाहिरण्यपक्षशकुणोभोरण्यो महान् सधस्थे ध्रुव आनिषत्तो नमस्ते अस्तु मामाहिग्नसि शिवो मोक्षासे पृथिव्यानोर्जपामोषादीनां विश्वायुष्कर्मा सप्रधानमस्पथे विश्वस्य मूर्धन्नधे देक्षसे श्रुतस्य मुग्धे ते हृदयमप्स्वायु अपोधत्तो दधिं भिन्दा शिवस्पर्जन्यादन्तरिक्षात् पृथिव्यास्ततो नो मृत्यावा इष्टो यज्ञो भृगोभिराशेर्दावसोभिः तस्य न इष्टस्य प्रेतस्य द्रवेणेहागमेः इष्टो अग्निराहोतप्यपर्तो न इष्टग्हविः स्वकेदं देवेभ्यो नमः यदा कोदात् समसस्रोद्धृतो वामनसो वा सम्भृत चक्षुषो वा तदा न प्रातः सुकृतामुलोकं यत्र ऋषायो जग्मः प्रथमज पुराणाः एतज्ञसाधस्थपरे ते दधामि यमावहाच्छवद् जातवेदाः अन्वागन्ता यज्ञपादर्व अत्र तज्ञस्माज्जानीत परमेभ्यो मन् एतञ्जानाथ परमेभ्यो मन् देवाः सदस्था विदरोपमस्याम् यदा गच्छात् पथदब्दवयाने रिष्टापूर्ते कृणवता विरस्मै स्वाग्ने प्रदे जागृहे त्वमिष्टापूर्ते सज्ञसृजधामयञ्च अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजामानश्च सेदता येन वहसि सहस्रं येणाग्न सर्ववेदसम् येन मयि यज्ञन्नो नयस्पर्देवेषु गन्तवे यद्दत्तं यत्पारादानं यत्पूर्तं याश्च दक्षिणाः तदग्निर्वैश्वकर्मणस्पर्देवेषु नो दधत् यत्र धारा अनापेता मधो अधृतस्य जयाः तदग्निर्वैश्वकर्मणस्पर्देवेषु नो दधत् ये अग्नयः पाञ्चजन्या अस्यां पृथिव्यामधि येषामसि त्वमुत्तमः प्रणोपातवे सुमः पात्रहत्याय शवासवृतनाशाख्याय च इन्द्रत्वा वर्तयामसे सहदानं गुरोः दक्षयन्तामहस्तमिन्द्रसम्पेन कुणारुम् अभिवृत्रं वर्धमानं पियारुमुपादामिन्द्रतवसा जगन्था विना इन्द्रमृधो जगिनी चायच्छापृतन्यतः तो अस्मां अभिदा सत्यधरङ्गमयातमाः
मृगाणभीमकोचरो गिरिष्ठा पारावताजगन्धापरस्याः सृगग्सायापविमिन्द्रदिग्मं विशत्रो अन्ताह्ले विमृधो नुदस्व वैश्वानरोण ऊतया प्रयातु परापताः अग्निर्न सुष्ठुतिरुप पृष्ठो दिव्यपृष्ठो अग्नः पृथिव्यां पृष्ठो विश्वावोषधीराविवेश वैश्वानरसहसा पृष्ठो अग्न्यः सनोदिवासरिषस्पादुनक्तम् अश्यामतं कामामग्ने तवोति अश्यामारयज्ञरायव सुवीरम् अश्यामवाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते पयन्ते अद्यरारिमाहि कामामुत्तानहस्तानमसोपसद्य यज्येष्ठेन मनसा यक्षिदेवानश्रेधतामन्माना विप्रो अग्ने धामच्छदग्निरिन्द्रो ब्रह्मा देवो बृहस्पतिः सचेतसो विश्वे देवा यज्ञं प्रावन्तु न शुभे संयविष्टदासुषोड्रग्रः पायिष्णुधि गिराः रक्षातोकमुदत्मना अतः माधवः पातु अस्मान् अग्निः देवः दुष्टरीतुः अदाभ्यः इदं क्षत्रं रक्षतु पातु अस्मान् रथन्तरमिति रथं तरं सामभिरिति सामाभिः पातु अस्मान् गायत्री छन्दसां विश्वरूपेति विश्वरूपा त्रिवृदिति त्रिवृत् नः विष्ठयेति विस्थया स्तोमः अह्नां समुद्रः वातः इदम् ओजः पिपर्तु उग्रा दिशाम् अभिभूतिरित्यभिभूतिः वयोधा इति वयः धाः शुचिः शुक्रे अहनि ओजसीना इन्द्र अधिपतिरित्यधिपतिः पिपृतात् अतः नः महि क्षत्रं विश्वतः धारय इदम् बृहत् साम क्षत्रभृदिति क्षत्रभृत् वृद्धवृष्णियमिति वृद्धवृष्णियम् तृष्टुभा ओजः शुभितम् उग्रवीरमित्युग्रवीरम् इन्द्र स्तोमेन पञ्चदशेनेति पञ्चदशेन मध्यम् इदम् वातेन सगरेण रक्षा प्राची दिशाम् सह यशा इति सह यशाः यशस्वती विश्वे देवाः प्रावृषा अह्ना सुवर्वतीति सुवहवती इदं क्षत्रम् दुष्टरम् अस्तु ओजः अनाधृष्टमित्यनाधृष्टम् सहस्रियं सहस्वत् वैरूपे सामन् इहा तत् शकेम जगत्या एनम् विक्षु एति वेशयामः विश्वे देवाः सप्तदशेनेति सप्तदशेन वर्चः इदं क्षत्रं सलिलवातमिति सलिलवातम् उग्रं धर्त्री दिशां क्षत्रम् इदं दाधार उपस्थेत्युपस्था आशानां मित्रवदिति मित्रावत् अस्तु ओजः मित्रावरुणेति मित्रा आवरुणा शरदा अह्ना चिकित्नु इति अस्मै राष्ट्राय मही शर्म यच्छतं वैराजे सामन् अधीति मे मनीषा अनुष्टुभेत्यनुस्तुभा संभृतमिति संभृतं वीर्यं सहः इदं क्षत्रं मित्रवदिति मित्रावत् आर्द्रदान्वित्यार्द्रदानो मित्रावरुणेति मित्रा आवरुणा रक्षतम् आधिपत्यैरित्याधिपत्यैः सम्राडिति सम्राट् दिशां सहसाम्नीति सहसाम्नी सहस्वती ऋतुः हेमन्तः विष्ठयेति विस्थया नः पिपर्तु अवस्युवाता इत्यवस्युवाताः
बृहतीः नो शक्वरीः इमं यज्ञम् अवन्तु नः घृताचीः सुवर्वतीति सुवहावती सुदुघेति सुदुघा नः पयस्वती दिशां देवी अवतु नः घृताची त्वं गोपाः पुर एतेति पुरः एता उत पश्चात् बृहस्पते याम्यां युङ्धि वाचम् ऊर्ध्वा दिशां रन्तिः आशा ओषधीनां संवत्सरेणेति संवत्सरेण सविता नः अह्नाम् रेवत् साम अतिच्छन्दा इत्यतिच्छन्दाः उच्छन्दः अजातशत्रुरित्यजाता शत्रुः स्योना नः अस्तु स्तोमत्रयस्त्रिगंश इति स्तोमत्रयस्त्रिगंशे भुवनस्य पत्नी विवस्वद्वात इति विवस्वत् वाते अभीति नः गृणाहि घृतवतीति घृतवती सवितः आधिपत्यैरित्याधिपत्यैः पयस्वती रन्तिः आशा नः अस्तु ध्रुवा दिशां विष्णुपत्नीति विष्णुपत्नी अघोरा अस्या ईशाना सहसः या मनोता बृहस्पतिः मातरिश्वा उत वायुः सन्धुवाना इति सन्धुवानाः वाताः अभीति नः गृणन्तु विष्टम्भ इति विस्तम्भः दिवः धरुणः पृथिव्याः अस्या ईशानाः जगतः विष्णुपत्नीति विष्णुपत्नी अस्या ईशाना जगतः विष्णुपत्नीति विष्णुपत्नी विश्वव्यचा इति विश्वव्यचाः इषयन्ति सुभूतिरिति सुभूतिः शिवा नः अस्तु अदितिः उपस्थ इत्युपस्थे वैश्वानरः नः ऊत्या पृष्ठः दिवि अन्विति नः अद्य अनुमतिरित्यनुमतिः अन्विति अन्विति इत् अनुमत इत्यनुमते त्वं कया नः चित्रः एति भुवत् कः अद्य युङ्क्ते ॐ नमः ते रुद्रमण्यवे उतो इति ते इषवे नमः नमः ते अस्तु धन्वने बाहुभ्यामिति बाहुभ्याम् उत ते नमः या ते इषुः शिवतमेति शिवतमा शिवं बभूव ते धनुः शिवा शरव्या या तव तया नः रुद्रा मृडया या ते रुद्रा शिवा तनूः अघोरा अपापकाशिनीत्यपापकाशिनी तया नः तनुवा शन्तमयेति शन्तमया गिरिशन्तेति गिरिशन्त अभीति चाकशीः याम् इषुं गिरिशन्तेति गिरिशन्त हस्ते बिभर्षि अस्तवे शिवां गिरित्रेति गिरित्र तां कुरु मा हिगंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिश अच्छा वदामसि यथा नः सर्वम् इत जगत् अयक्ष्मं सुमना इति सोमना आह असत् अधीति अवोचत् अधिवक्तेत्यधिवक्ता प्रथमः दैव्यः भिषक अहीन् च सर्पान् जम्भयन् सर्वाः च यातु धान्य इति यातु धान्यः असौ यः ताम्रः अरुणः उत बभ्रुः सुमङ्गल इति सुमङ्गलः ये च इमां रुद्राः अभितः दिक्षु श्रिताः सहस्रश इति सहस्राशः अवेति एषाम् एडः हीमहे असौ यः अवसर्पतीत्यवसर्पति नीलग्रीव इति नीलग्रीवः विलोहित इति विलोहितः उत एनम् गोपा इति गोपाः अदृशन् अदृशन् उदाहार्य इत्युदाहार्यः उत एनम् विश्वा भूतानि सह दृष्टः मृडयाति नः नमः अस्तु नीलग्रीवायेति नीलग्रीवाय सहस्राक्षायेति सहस्र अक्षाय मीढुषे अथो इति ये अस्या सत्त्वानः अहं तेभ्यः अकरं नमः
प्रेति मुञ्चा धन्वनः त्वम् उभयोः आर्त्नियोः ज्याम्याः च ते हस्ते इषवः परेति ताः भगव इति भगवः वप अवतत्येत्यवातत्य धनुः त्वम् सहस्राक्षेति सहस्र अक्ष शतेषुध इति शत इषुधे निशीर्येति निशीर्य शल्यानां मुखा शिवः नः सुमना इति सुमनाः भव विज्यमिति वीज्यं धनुः कपर्दिनः विशल्यः बाणवानिति बाणवान् उत अनेशन् अस्य इषवः आभुः अस्य निषङ्गतिः या ते हेतिः मीढुष्टमेति मीढुः तम हस्ते बभूव ते धनुः तया अस्मान् ఓం నమో ఇందిరాదేవ్యై నమో నమః. చక్కని మధురమైనటువంటి వేదమంత్ర నాద విశేషాలతో అత్యంత మాధుర్యయుక్తమైనటువంటి పరిమళభరితమైన పుష్ప విశేషాలు అదిగో భక్తిపూర్వకంగా సాంకేతిక రూపంలో ప్రకాశిస్తున్నటువంటి మంత్రమూర్తి యంత్రమూర్తి అయినటువంటి పద్మావతీదేవి యొక్క దివ్య మాంగళ్య స్వరూపానికి చక్కగా క్షీరాభిషేకం, యథావిధిగా హరిద్రాచూర్ణ జలాభిషేకం, పసుపు పొడితో చక్కగా మిశ్రితమైనటువంటి పరిమళభరితమైన శ్రీగంధ పరిమళాలతో కూడినటువంటి చక్కని అభిషేకాన్ని నిర్వహించారు. అమ్మవారి యొక్క మాంగళ్య రూపానికి యంత్రమంత్ర క్రియాసిద్ధిరూపా సర్వసుఖాత్మికా యజనాదిమయీ మహ్యం ఇందిరేష్టం ప్రయచ్చతు. అమ్మా ఇందిరాదేవి, మేము కోరుకున్నటువంటి మా యొక్క సంకల్పాన్ని, మా కోరికను చక్కగా అందివ్వవా తల్లి. ఇటువంటిదట అమ్మవారు యంత్రమంత్ర క్రియాసిద్ధి రూపాన్ని. ఆమె యొక్క ఆవిర్భావమే స్వయంగా అమ్మవారిని దర్శించాలని వైకుంఠాన్ని వదిలి రాజకుమార రూపంలో సగుణ రూపంతో స్వామి వైకుంఠాన్ని వదిలిపెట్టి కొల్హాపురానికి వచ్చి, కొల్హాపురంలో కూడా అమ్మవారి దర్శనం ఆయనకు జరగలేదు. అక్కడ విన్నటువంటి తన యొక్క ఆ అమ్మవారి యొక్క వాణి మాట, అదృశ్యవాణి మాట రూపంలో విని దాని ప్రకారం బయలుదేరి వచ్చి ఇక్కడికి సువర్ణముఖరి నదీ తీరంలో తన చేతిలోని కుంతాయుధంతో పద్మసరోవరాన్ని నిర్మించి 12 సంవత్సరాల తపస్సును సాగించి తన హృదయంలో ఉన్నటువంటి ఆ శక్తి రూపం నిరాకారం, నిర్లేపం, నిరంజనంగా తాను ఎలాగైతే ఉంటాడో అలాగే శక్తి కూడా నిరాకారం. అటువంటి నిరాకారమైన శక్తిని తనతో పాటుగా ఉన్నప్పుడు, పరమాత్మతో ఉన్నప్పుడు శక్తి కూడా నిరాకారమే. నిజానికి శక్తి ఎప్పుడూ నిరాకారమే, ఎందుకంటే పరమాత్మ రూపం కాబట్టి శక్తి ఎప్పుడూ నిరాకారం. దాని ప్రతిక్రియ మాత్రమే సాకారం. ఆ శక్తి యొక్క ప్రతిక్రియ ఇక్కడ మైండ్ అండ్ మ్యాటర్ అనేటువంటి పేరుతో ఇప్పుడు మనం చూస్తున్న విశ్వరూపంలో కనబడుతుంది. అందుకనే ఇక్కడ దాన్నే చెబుతూ యంత్ర మంత్ర క్రియాసిద్ధి రూప సర్వసుఖాత్మిక. ముందు జీవుడు ఉండడానికి కావలసిన, గృహస్థు ఉండడానికి కావలసిన గృహాన్ని నిర్మించి మళ్ళీ గృహస్థు లోపల గృహప్రవేశం చేస్తాడు. అట్లాగే పరమాత్మ జీవుడుగా తాను శరీరాది విశేషాలను నిర్మించుకుని లోపలికి వస్తున్నాడు. అటువంటి ఆ తల్లి మానవ ధారణ స్వీకరిస్తున్నాడు. విసృజద్భ్య ఇతి విసృజద్భ్యః చ వహ నమః నమః అస్యద్భ్య ఇత్యస్యద్భ్యః విద్యద్భ్య ఇతి విద్యద్భ్యః చ వహ నమః నమః శ్రేయోవసీయ ఆయత్ సంభూతం భూతం చిత్రకేతుఃప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాతపంజస్తపన్నభితపన్
रोचनो रोचमानः शोभनः शोभमानः कल्याणः పంపినట్టివాడు చేరి ఇంటికి రాడటే. ఇప్పుడింత
नमः आसीनेभ्यः शयानेभ्यः चापः नमः नमः स्वपद्भ्य इति स्वपत्भ्यः जाग्रद्भ्य इति जाग्रत्भ्यः चापः नमः नमः तिष्ठद्भ्य इति तिष्ठत्भ्यः धावद्भ्य इति धावत्भ्यः चापः नमः नमः सभाभ्यः सभापतिभ्य इति सभापतिभ्यः चापः नमः नमः अश्वेभ्यः अश्वपतिभ्य इत्यश्वपतिभ्यः चापः नमः नमः आव्याधिनीभ्य इत्याव्याधिनीभ्यः विविध्यन्तेभ्य इति विविध्यन्तेभ्यः चापः नमः नमः उगणाभ्यः त्रिगंहतेभ्यः चापः नमः नमः गृत्सेभ्यः गृत्सपतिभ्य इति गृत्सपतिभ्यः चापः नमः नमः व्रातेभ्यः व्रातपतिभ्य इति व्रातपतिभ्यः चापः नमः नमः गणेभ्यः गणपतिभ्य इति गणपतिभ्यः चापः नमः नमः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्य इति विश्वरूपेभ्यः चापः नमः नमः महद्भ्य इति महत्भ्यः क्षुल्लकेभ्यः चापः नमः नमः रथिभ्य इति रथिभ्यः अरथेभ्यः चापः नमः नमः रथेभ्यः रथपतिभ्य इति रथपतिभ्यः चापः नमः नमः सेनाभ्यः सेनानिभ्य इति सेनानीभ्यः चापः नमः नमः क्षत्रुभ्य इति क्षत्रुभ्यः संग्रहीतृभ्य इति संग्रहीतृभ्यः चापः नमः नमः तक्षभ्य इति तक्षाभ्यः रथकारेभ्य इति रथकारेभ्यः चापः नमः नमः कुलालेभ्यः कर्मारेभ्यः चापः नमः नमः पुञ्जिष्टेभ्यः निषादेभ्यः चापः नमः नमः इषुकुर्भ्य इति शुकृतभ्यः धन्वकृभ्य इति धन्वकृतभ्यः चापः नमः नमः मृगयुभ्य इति मृगयुभ्यः श्वनिभ्य इति श्वनिभ्यः चापः नमः नमः श्वभ्य इति श्वभ्यः श्वपतिभ्य इति श्वपतिभ्यः चापः नमः नमः भवाय च रुद्राय च नमः सर्पाय च पशुपतय इति पशुपतये च नमः नीलग्रीवायेति नीलग्रीवाय च शितिकण्ठायेति शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशायेति व्युक्तकेशाय च नमः सहस्राक्षायेति सहस्र अक्षाय च शतधन्वन इति शतधन्वने च यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ
పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగా పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కల కల పలుకా
ॐ